गगनक्रीडः गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डः गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णः विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धः विघ्नराजो गजाननः भीमप्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुः लम्बकर्णो महाबलः नन्दनालम्पटो भीमः मेघनाथो गणञ्जयः विनायको विरूपाक्षो धीरशूरो वरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षः उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धसिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटं-कटो राजपुत्रः शालकः सम्मितोमितः कूष्माण्डसामसम्भूतिः दुर्जयो धूर्जयो जयः भूपतिर्भुवनेशानो भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखः विश्वरूपो निधिर्घृणिः कविः कवीनां वृषभः ब्रह्मण्यो ब्रह्मणस्पतिः ज्येष्ठराजो निधिपतिः निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यकः करहतिध्वस्तसिन्धु सलिलोपूषदन्तभित् उमाङ्ककेलिकुतुकी मुक्तिदः कुलपालनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहत दैत्यश्रीः पादाहतिजितक्षितिः सद्यो जातः स्वर्णभुजः मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रहसनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खड्गधरो खण्डेन्दुकृतशेखरः चित्राङ्गश्यामदशनो भालचन्द्रश्चतुर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गणपतिध्वजी देवदेवः स्मरप्राणदीपको वायुकीलकः विभश्चिद्वरदो नादोन्नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्राजीनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपघ्नः शम्भुहास्यभूः शम्भुतेजशिवाशोकहारी गौरीसुखावहः उमाङ्गमलजो गौरी तेजो भूः स्वर्धुनी भवः यज्ञकायो महीनादो गिरिवर्ष्माशुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्ध्ना ककुप्श्रुतिः ब्रह्माण्डकुम्भचिद्व्योम फालः सत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषोऽग्न्यर्कः सोमदृक् गिरीन्द्रैकरदो धर्मः धर्मिष्ठो सामबृंहितः ग्रहर्क्षदशवो वाणी जिह्वो वासवनासिकः कुलाचलांस सोमार्क खण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलीकोतारकानखः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोत्कटः व्योमनाभिः श्रीहृदयो मेरुपृष्णोर्नवोदरः कुक्षिस्थयक्षकन्धर्व रक्षः किन्नरमानुषः पृथ्वीकटिः सृष्टिलिङ्गः शैलो रुद्रस्रजानुकः पातालजङ्घो मुनिपात् कालाङ्गुष्ठस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूलः हृदयालननिश्चलः हृत्पद्मकर्णिकाशाली वियत्केलिसरोवरः सद्भक्तध्याननिगडः पूजावारी निवारितः प्रतापी कश्यपस्सुतः गणपो विष्टपीबली यशस्वी धार्मिकः सोजाः प्रमथः प्रमथेश्वरः चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थः रत्नसिंहासनाश्रयः तीव्राशिरोधृतपदः ज्वालिनी मौलिलालितः
नन्दानन्दितपीठश्रीः भोगदाभूषितासनः सकामदायिनी पीठः स्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्या नित्यावतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्याम्बुजालयः लिपिपद्मासनाधारः वह्निधामत्रयालयः उन्नतप्रवदो गूढ गुल्फः संवृत्तपार्ष्णिकः पीनजङ्घः शिष्टजानुः स्थूलोरुप्रोन्नमत्कटिः निम्ननाभिस्थूलकुक्षि पीनवक्षा बृहद्भुजः पीनस्कन्धो कम्पुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्गः सव्यदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तवकाकारतुम्भाग्रः रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटको सर्पग्रैवेयकाङ्गदः सर्पकक्ष्योदराबन्धः सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरः रक्तमाल्यविभूषणः रक्तेक्षणो रक्तकरः रक्तताल्वोष्ठपल्लवः श्वेतः श्वेताम्बरधरः श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरवीजितः सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः सर्वदैककरः शार्ङ्गी बीजापूरगदाधरः इक्षुचाबधरः शूली चक्रपाणी सरोजभृत् पाशीधृतोत्पलः शाली मञ्जरीभृत् स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रवान्मुद्गरायुधः पूर्णपात्रीकम्बुधरः विधृताळीसमूहकः मातुलिङ्गधरः च्यूतकलिकाभृत्कुठारवान् पुष्करस्थस्वर्णखटी पूर्णरत्नाभिवर्षकः भारतीसुन्दरीनाथः विनायकरतिप्रियः महालक्ष्मीप्रियतमः सिद्धलक्ष्मीमनोहरः रमारमेशपूर्वाङ्गः दक्षिणो मामहेश्वरः महीवराहवामाङ्गः रतिकन्दर्पपश्चिमः आमोदमोदजननः स्वप्रमोदप्रमोदनः समेधितः समर्थश्री बुद्धिसिद्धिप्रवर्तकः दत्तसौमुख्यः सुमुखः कान्तिकन्दलिताश्रयः मदनावत्याश्रिताङ्घ्रि कृतवैमुख्यदुर्मुखः विघ्नसम्पल्लवोपघ्न सेवो निद्रमदद्रवः विघ्नकृन्निघ्नचरणः द्राविणी शक्तिसत्कृतः तीव्रा प्रसन्ननयनः ज्वालिनी पालनैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्रश्रीः अधिष्ठितवसुन्धरः वसुन्धरा मनोमोद महाशङ्खनिधिप्रभुः नमद्वसुमतीमौळि महापद्मनिधिप्रभुः सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः ईशानमूर्धा देवेन्द्रशिखा पवननन्दनः अग्रप्रत्यग्रनयनः दिव्यास्त्राणां प्रयोगवित् ऐरावतादिसर्वाशावारणावरणप्रियः वज्राद्यस्त्रपरिवारः गणचण्डसमाश्रयः जया जयपरिवारः विजया विजयावहः अजिदार्चितपादाब्जः नित्यानित्यवतंसितः विलासिनीकृतोल्लासा शौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलः सुमङ्गलः इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिनिषेवितः सुभगा संश्रितपदः ललिता ललिताश्रयः कामिनी कामनः काममालिनी केलिलालितः सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलिनी कामुको वामारामो ज्येष्ठा मनोरमः रौद्रीमुद्रितपदाब्जः हुम्बीजस्तुङ्गशक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावास मधुघूर्णितलोचनः
उच्छिष्टगण उच्छिष्ट गणेशो गणनायकः सार्वकालिकसंसिद्धिः नित्यशैवो दिगम्बरः अनपायो अनन्तदृष्टिः अप्रमेयोऽन्तरामरः अनाविलो प्रतिरथो ह्यच्युतोऽमृतामक्षरः अप्रतर्क्योक्षयोज्जयो अनाथश्चानामयः अमोघसिद्धिरद्वैतो अघोरो प्रतिमाननः अनाकारोऽब्धिभूम्यग्नि बलघ्नो व्यक्तलक्षणः आधारपीठ आधाराधेयवर्जितः आघुकीर्तन आशापूरक आघुमहारथः इक्षुसागरमध्यस्थः इक्षुभक्षणलालसः इक्षुचापातिरेकश्रीः इक्षुचापनिषेवितः इन्द्रगोपसमानश्रीः इन्द्रनीलः समद्युतिः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः इन्द्रप्रिय इडाभागः इडाधाम्नेन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशानः ईशानसुत इतिः ईशानत्रयकल्पान्तः ईहामात्रविवर्जितः उपेन्द्र उडुभृमौलिः उण्टेरकब्बलिप्रियः उन्नताननवुत्तुङ्गः उदारत्रिदशाग्रणिः ऊर्जस्वानूष्मलमदः ऊहापोहदुरासदः ऋग्यजुस्सामसम्भूतिः ऋद्धिसिद्धिप्रवर्तकः ऋजुचित्तैकसुलभः ऋणत्रयविमोचकः लुप्तविघ्नस्वभक्तानां लुप्तशक्तिः सुरद्विषां लुप्तश्रीर्विमुखार्चानां लूताविस्फोटनाशनः एकारपीठमध्यस्थः एकपादकृतासनः एजिताखिलदैत्यश्रीः एथिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्यम् ऐहिकामुष्मिकप्रदः ऐरम्मदसमोन्मेषम् ऐरावतनिभाननः ओङ्कारवाच्य ओङ्कारः ओजस्वानौषधीपतिः औदार्यनिधिरौद्धत्य धुर्यौन्नत्यनिस्वनः अङ्कुशस्सुरनागानाम् अङ्कुशस्सुरविद्विषाम् असमस्तविसर्गान्त पदेषु परिकीर्तितः कमण्डलुधरकल्पः कपर्दीकलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदा कदम्बगोलकाकारं कूष्माण्डगणनायकः कारुण्यदेहकपिलः कथकक्कटिसूत्रभृत् खर्वखड्गप्रियः खड्गखान्तान्तस्तखनिर्मलः खट्वाङ्गशृङ्गनिलयः खट्वाङ्गीखदुरासदः गुणाढ्यो गहनोगस्थो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुहाब्धिस्थः गुरुगम्यो गुरोर्गुरुः घण्टाघर्घरिकामाली घटकुम्भो घटोदरः चण्डश्चण्डेश्वरः सुहृत् चण्डीशश्चण्डविक्रमः चराचरपदिश्चिन्ता मणिचर्वणलालसः छन्दश्चन्दो वपुश्चन्दो दुर्लक्ष्यश्चन्दविग्रहः जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः झलझलोल्लसद्दान झङ्गारिभ्रमराकुलः टङ्कारस्फारसम्रावष्टङ्कारमणिनूपुरः ठद्वयी पल्लवान्तस्थ सर्वमन्त्रैकसिद्धिदः डिण्डिमुण्टो डाकिनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदितो ढौको ढुण्डिविनायकः तत्त्वानां परमं तत्त्वं तत्त्वं पदनिरूपितः तारकान्तरसंस्थानः तारकस्तारकान्तकः स्थाणुस्थाणुप्रियस्थाता स्थावरं जङ्गमं जगत् दक्षयज्ञप्रमथनो दाता दानवमोहनः दयावान् दिव्यविभवः दण्डभृद्दण्डनायकः दन्तप्रभिन्नाभ्रमालो दैत्यवारणदारणः दंष्ट्रालग्नद्विपकटो देवार्धनृगजाकृतिः धनधान्यपदर्धन्यो धनदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः नन्दो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योमपरं धाम परमात्मा परं पदं परात्परः पशुपति पशुपाशविमोचकः पूर्णानन्दपरानन्द
पुराणपुरुषोत्तमः पद्मप्रसन्ननयनः प्रणतज्ञानमोचनः प्रमाणप्रत्ययातीतः प्रणतार्तिनिवारणः हलहस्तफणिपतिः भेत्कारफाणितप्रियः बाणार्चिताङ्घ्रियुगलः बालकेलिकुतूहले ब्रह्मार्चितपदः ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः बृहन्नादाग्रचित्कारो ब्रह्माण्डावलिमेखलः भ्रूक्षेपदत्तलक्ष्मीकः भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूदिदो भूतिभूषणः भव्यो भूतालयो भोग दाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः मेखलावान् मन्दगतिः मदिमत्कमलेक्षणः महाबलो महावीर्यो महाप्राणो महामनाः यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणार्चितः रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्ष्यं लक्ष्यप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः लानप्रियो लास्यपरो लाभकृल्लोकविश्रुतः वरेण्यो वह्निवदनः वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुः विधाता विश्वतो मुखः वामदेवो विश्वनेता वज्रिवज्रनिवारणः विश्वबन्धनविष्कम्भ आधारो विश्वेश्वरप्रभुः शब्दब्रह्म समप्राप्य शम्भुशक्तिगणेश्वरः शास्ताशिखाग्रनिलयः शरण्यशिखरीश्वरः षड्रतकुसुमस्रग्वि षडाधारः षडक्षरः संसारवैद्यसर्वज्ञः सर्वभेषजभेषजं सृष्टिस्थितिलयक्रीड सुरकुञ्जरभेदनः सिन्दूरितमहाकुम्भ सदस्सद्व्यक्तिदायकः साक्षी समुद्रमथनः स्वसंवेद्य स्वदक्षिणः स्वतन्त्रसत्यसङ्कल्पः सामगानरतः सुखी हंसो हस्तिपिशाचीशो हवनं हव्यकव्यभुक् हव्यो हुतप्रियो हर्षो हृल्लेखा मन्त्रमध्यगः क्षेत्राधिपक्षमा भर्ता क्षमा परपरायणः क्षिप्रक्षेमकरक्षेमानन्दक्षोणीसुरद्रुमः धर्मप्रदोर्धदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः आभिरूपकरो वीरश्रीप्रदो विजयप्रदः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः मेधादकीर्तिद शोकहारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः पराभिचारशमनो दुःखभञ्जनकारकः लवस्त्रुडिकलकाष्ठा निमेषस्तत्परः क्षणः घटिमुहूर्तं प्रहरो दिवानक्तं महर्निशं पक्षो मासोयनं वर्षं युगं कल्पो महालयः राशिस्तारातिथिर्योगो वारकरणमंशकं लग्नं होराकालचक्रं मेरुः सप्तर्षयो ध्रुवः राहुर्मन्दकविर्जीव बुधो भौमः शशिरविः कालसृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत् भूरापोऽग्निर्मरुत् व्योमहङ्कृति प्रकृति पुमान् ब्रह्म विष्णु शिवो रुद्र ईशशक्तिः सदाशिव त्रिदशापितरः सिद्धाः यक्षा रक्षांसि किन्नराः साध्या विद्याधरा भूता मनुष्या पशवः खगा समुद्राः सरितः शैला भूतं भव्यं भवोद्भवः सङ्ख्यापादञ्जलं योगः पुराणानि श्रुतिस्मृतिः वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकं वैखानसं भागवतं सात्पदं पाञ्चरात्रकं शैवं पाशुपतं कालमुखं भैरवशासनं शाक्तं वैनायकं शौरं जैनमार्हतसंहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनं बन्धो मोक्षः सुखं भोगो योगः सत्यमणुर्महान् स्वस्तिहुं फट् स्वधा स्वाहा श्रौषड्वौषड्वषण्णमः ज्ञानं विज्ञानमानन्दो बोधः संविच्छमो यमः एक एकाक्षराधार एकाक्षरपरायणः एकाग्रधीरेकवीर एकानेकस्वरूपधृक्
द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्विपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिगः त्रिधा मात्रिकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादि त्रिशक्तिशस्त्रिलोचनः चतुर्बाहुश्चतुर्दन्तः चतुरात्मा चतुर्मुखः चतुर्विधोपायमयः चतुर्वर्णाश्रमाश्रयः चतुर्विधवचो वृत्ति परिवृत्तिप्रवर्तकः चतुर्थी पूजनप्रीतः चतुर्थी तिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्यकृत् पञ्चाधार पञ्चवर्ण पञ्चाक्षरपरायणः पञ्चतालपञ्चकरः पञ्चप्रणवभावितः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्ष्यप्रियः पञ्चबाण पञ्चशिवात्मकः षट्कोणपीठषट्चक्रधामा षड्ग्रन्थिभेदकः षडध्वध्वान्तविध्वंसी षडङ्गुलमहाह्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्मी भयभञ्जनः षट्तर्कदूरषट्कर्म निरत षट्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः सप्ताङ्गराज्यसुखद सप्तर्षिगणमण्डितः सप्तच्छन्दोनिधिः सप्तहोता सप्तस्वराश्रयः सप्ताब्धिकेलिकासारः सप्तमात्रनिषेवितः सप्तच्छन्दोमोदमदः सप्तच्छन्दोमखप्रभुः अष्टमूर्तिध्येयमूर्ति अष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभूः अष्टपत्राम्बुजासनः अष्टशक्तिसमृद्धश्री अष्टैश्वर्यप्रदायकः अष्टपीठोपपीठश्री अष्टमातृसमावृतः अष्टभैरवसेव्यः अष्टवसुवन्द्यः अष्टमूर्तिभृत् अष्टचक्रस्फुरमूर्तिः अष्टद्रव्यहविप्रियः नवनागासनाध्यासी नवनिध्यनुशासिता नवद्वारपुराधारो नवाधारनिकेतनः नवनारायणस्तुत्यो नवदुर्गानिषेवितः नवनाथमहानाथो नवनागविभूषणः नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः एकादशादिभिरुद्रैः स्तुत एकादशाक्षरः द्वादशोद्दण्डदोर्दण्डः द्वादशान्तनिकेतनः त्रयोदशभिधा भिन्न विश्वदेवाधिदैवतं चतुर्दशेन्द्रवरदः चतुर्दशमनुप्रभुः चतुर्दशादिविद्याढ्याः चतुर्दशजगत्प्रभुः सामपञ्चदशः पञ्चदशी शीतांशुनिर्मलः षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावास षोडशेन्दुकलात्मकः कला सप्तदशी सप्तदश सप्तदशाक्षरः अष्टादशद्वीपपतिः अष्टादशपुराणकृत् अष्टादशौषधिसृष्टिः अष्टादशविधिस्मृतः अष्टादशलिपिव्यष्टि समष्टिज्ञानकोविदः एकविंशपुमानेक विंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेशः सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवाधीश चतुस्त्रिंशन्महाह्रदः षट्त्रिंशत्तत्त्वसम्भूति अष्टात्रिंशत्कलातनुः नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः पञ्चाशद्विष्णुशक्तिश पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुः श्रेणी त्रिषष्ट्यक्षरः संश्रयः चतुष्षष्ट्यर्ननिर्णेता चतुष्षष्टिकलानिधिः
चतुष्षष्टिमहासिद्धयोगिनीवृन्दवन्दितः अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दः शतधृतिः शतपत्रायते क्षणः शतानीकः शतमखः शतधारावरायुधः सहस्रपत्रनिलयः सहस्रफणभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः दशसाहस्रफणभृत् फणिराजकृतासनः अष्टाशीतिसहस्राद्या महर्षिस्तोत्रयन्त्रितः लक्षाधीशप्रियाधार लक्षाधारमनोमयः चतुर्लक्षजपप्रीतः चतुर्लक्षप्रकाशितः चतुरशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः शिवाभवाद्युष्टकोटिविनायकधुरंधरः सप्तकोटिमहामन्त्र मन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणीप्रणतपादुकः अनन्तनामानन्तश्रीः अनन्तानन्तसौख्यदः। ॐ श्री तरुणगणपतिये नमः। ॐ श्री तरुणगणपतिये नमः। ॐ श्री तरुणगणपतिये नमः।